శ్రీ మహాగణాధిపతి నమః, శ్రీ గురుభ్యో నమః, శ్రీ మహాసరస్వతి. మంచినీళ్ళు ఉన్నాయా మీ అందరి దగ్గర? ఆచమ్య ఓం కేశవాయ స్వాహ, ఓం నారాయణాయ స్వాహ, నారాయణాయ స్వాహ, మాధవాయ స్వాహ. మళ్ళీ ఓం కేశవాయ నమః, ఓం నారాయణాయ నమః, ఓం మాధవాయ నమః, గోవిందాయ నమః. ఎవరైనా అందరూ చేయని వాళ్ళు చేసుకోండి, మీకే ఎవరి నీళ్ళు వాళ్ళు తీసుకుని చేసుకోండి. అమ్మాయి చేసుకున్నారా? ఓం కేశవాయ నమః, ఓం నారాయణాయ నమః. శ్రీ మహావిష్ణురాజ్ఞయా ప్రవర్తమాన సత్య బ్రహ్మణ ద్వితీయ ప్రార్థే శ్వేతవరాహకల్పే వయస్సుమనంతరే కలియుగే ప్రథమోపాదే శ్రీలంకాద్వీపే శాంకరీ శంకర పాద సన్నిధో అస్మిన్ వర్తమాన వ్యావహారిక చాంద్రమానేన శ్రీ శోభకున్నామ సంవత్సరే దక్షిణాయనే హేమంత ఋతౌ పుష్యమాసే శుక్లపక్షే పంచమ్యాం తిథౌ. ఇవాళ తిథి ఏమిటి? పంచమికి ఏమిటి ప్రత్యేకత? అమ్మవారు పంచమి పంచభూతేసి పంచసంఖ్యోపచారిణి. ఆ రోజు అమ్మవారి యాగం జరుగుతుంది. మీకు యోగం చూడండి. శుభతిథో శుభవాసరే శుభనక్షత్రే శుభయోగే శుభకరణ గుణ విశేష విశిష్టాయాం శుభతిథో. ఇప్పుడు మీ గోత్రనామాలు చెప్పండి. ఎవరు గోత్రం వారిది పైకి చెప్పండి. పరాశర గోత్రోద్భవస్య శ్రీ విశ్వనాథనామధేయస్య శ్రీకృనామధేవత్యాయాः శ్రీ ధర్మశంసితానామధేవత్యాయాः శ్రీ సత్యశాశ్వతవత్తనామధేయస్య శాండిల్య గోత్రోద్భవస్య శ్రీ విద్యాసమేత శ్రీ శాండిల్యనామధేయస్య. ఇప్పుడు అందరూ గోత్రనామాలు చెప్పుకున్నారా? ఇప్పుడు చెప్పండి మిగతాది. అస్మాకం సహకుటుంబానాం క్షేమ స్థైర్య ధైర్య విజయ అభయ ఆయుః ఆరోగ్య ఐశ్వర్య అభివృద్ధ్యర్థం ధర్మార్థ కామ మోక్ష చతుర్విధ ఫల పురుషార్థ సిద్ధ్యర్థం మమ నిర్వర్తిత సకల కార్యేషు ఇదే ఒక్కసారి తుడిచి ఇచ్చేస్తా. తుడి తుడిచి ఇస్తా. అమ్మగారు కూర్చోండి. క్రియమాణ కరిష్యమాణ వర్తమాన భవిష్యమాణ సూచిత ఆగామి సర్వారిష్ట నివారణార్థం. మీ మనసులో ఉన్నటువంటి సంకల్పం చెప్పుకోండి. మీ మనసులో ఉన్నటువంటి కోరిక. మమ మనస్సంకల్పిత సకల కార్యేషు దిగ్విజయత ఫల సిద్ధ్యర్థం శ్రీ మహాకాళి మహాలక్ష్మి మహాసరస్వతి స్వరూపిణి శ్రీ లలిత పరావట్టారిక దేవత సంపూర్ణ అనుగ్రహ సిద్ధ్యర్థం శ్రీ శాంకరి దేవత సంపూర్ణ అనుగ్రహ సిద్ధ్యర్థేన. ముందుగా గణపతయ ఇదన్న మమ మనసులో అనుకోండి. పైకి నేను మంత్రం చెప్పినా మనసులో మీరు త్యాగం అనుకోండి. నేను త్యాగం చెప్తాను. ఓం గణానాం త్వా గణపతిం హవామహే కవిం కవీనాముపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పత ఆనశృణ్వన్నోతివిశ్చేదసాదనః స్వాహా. గణపతేదం నమః. ఓం గణానాం త్వా గణపతిం హవామహే కవిం కవీనాముపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పత ఆనశృణ్వన్నోతివిశ్చేదసాదనః స్వాహా. గణపతేదం నమః. ఓం గణానాం త్వా గణపతిం హవామహే కవిం కవీనాముపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పత ఆనశృణ్వన్నోతివిశ్చేదసాదనః స్వాహా. గణపతేదం నమః. ఓం గణానాం త్వా గణపతిం హవామహే కవిం కవీనాముపమశ్రవస్తమం హవామహే కవిం కవీనాముపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పత ఆనశృణ్వన్నోతివిశ్చేదసాదనః స్వాహా. గణపతయైదం నమః. ఇప్పుడు అందరూ కూడా ఆదిత్యాది నవగ్రహాయ ఇదం నమః అనుకుంటూ ఉండండి. ఆదిత్యాది నవగ్రహ దేవతాభ్యో బహువచనం వాళ్ళంతా 9 మంది కదా. మరి దేవతాయ అంటే ఒక్కళ్ళకి, దేవతాయి అంటే ఏంటి? దేవతాభ్యో ప్లోరల్ అన్నమాట. అందరూ కూడా ఆదిత్యాది నవగ్రహ దేవతాభ్యో ఇదన్న మమ అనుకుంటూ ఉండండి. సత్యేంద్ర సావర్తమానో నివేశన్ అమృతమత్యంజాహిరణ్యేన సవతారథేనా దేవో యాత పూర్ణావిపశ్యన్ స్వాహ. తపసానంతమాయాంతరాయాశ్చ వాక్యా లక్ష్మీ స్వాహ. ఉపైతమాన్ దేవసగ కీర్తిశ్చ మరణాసః ప్రాదుర్భూతోऽస్మి రాష్ట్రేऽస్మిन् కీర్తిమర్త్యం దదాతు మే స్వాహ. క్షిప్తివాసామలాన్ జ్యేష్ఠామలక్ష్మీన్నాశయామ్యహం అభూతిమసమృత్యుం చ సర్వార్నిర్ణతమే గ్రహాత్ స్వాహ. గంధద్వారాంధరాదర్శాన్ నిత్యవష్టాంగిరీశినీన్ ఈశ్వరీకం సర్వభూతానాం తామిహ వపే శ్రీం స్వాహ. మనసః కామమాకూతిం వాచः సత్యమసీమిః పశూనాం రూపమన్నస్తమే శ్రీ శ్రేయతామిహ స్వాహ. కర్తమేన ప్రజాభూతా మయి సంభవ కర్తమా శ్రీం వాసే మే కులే మాతరం పత్నాలీం స్వాహ. ఆపశ్రజంత స్నిగ్ధాని చ క్లేదవసమయగృహే నిజదేవీం మాతరం శ్రీం వాసే మే కులే స్వాహ. ఆర్ద్రాం పుష్కరిణీం పుష్టిం పింగళాం పద్మాలినీం చంద్రాం హిరణ్మయీం లక్ష్మీం జాతవేదోమవావహ స్వాహ. ఆర్ద్రాం యఃకరిణీమిష్టిం సువర్ణాం హేమమాలినీం సూర్యాం హిరణ్మయీం లక్ష్మీం జాతవేదోమవావహ స్వాహ. తామావహ జాతవేదో లక్ష్మీమనపగామినీం యస్యాం హిరణ్యం ప్రబోధంగావో దాస్యో స్వాహాన్ విందేయం పురుషానహం స్వాహ. యశ్చ ప్రేతో భూత్వా జుహుయాదాత్యమన్నహం శ్రేయ పంచదహత్యంద్ర శ్రీకామస్తతం జపేత్ స్వాహ. ఆనందః కర్తమస్యేవ క్లేదయతి విష్టుతాः హృదయస్తేత్ర పుత్రా స్వయం శ్రీరేవ దేవతా స్వాహ. పత్నానినే పద్మవూరో పద్మాక్షే పద్మసంభవే త్వం మాం భయస్వ పద్మాక్షి येन సౌఖ్యం లభామ్యహం స్వాహ. అశ్వదాయ చ గోదాయ ధనదాయ మహాధనే ధనం మే జుషుతాం దేవీం సర్వకామార్థే స్వాహ. పుత్రపౌత్రధనం హస్త్య స్వాజా విగోర్ధం ప్రజానాం భవసి మాతా ఆయుష్మంతం కరోతు మాం స్వాహ. చంద్రాభాన్ లక్ష్మీమేషానాం సూర్యాభాం శ్రియమేశ్వరీం చంద్రసూర్యాగ్నిసర్వాభాం శ్రీమహాలక్ష్మీముపాస్మహే స్వాహ. ధనమగ్నిర్ధనం వాయుర్ధనం సూర్యాధనం వసుః ధనమింద్రా బృహస్పతిర్వరుణం ధనమశ్నుతే స్వాహ. వైనతేయ సోమం పిబ పదవృత్రः సోమందనస్సు సోమినో మह्यं దదాతు సోమినే స్వాహ. న క్రోధో న మాత్సర్యం న లోభో నాశవామతిः భవంతు కృతపుణ్యానాం భక్తానాం శ్రీసూక్తం జపేత్ సదా స్వాహ. వర్షन्तు దేవి భావృతవ విద్యుతः రోహन्तु సర్వబీజాన్యవద్రం మద్విషో జहि స్వాహ. పద్మప్రియ పత్నిరత్నహస్తే పత్నాలయ పద్మలాయితాక్షి విశ్వప్రియ విష్ణుమనోనుకూలే తత్పాదపద్మం మయి సన్నిధత్సు స్వాహ. వ్యాసా పద్మాసనస్థా విపులకటితటే పద్మవత్రాయితాక్షి గంభీరావర్తనాభిస్తనాభరణమితా శుభ్రవస్తోత్తరీయా స్వాహ. లక్ష్మీ దివ్యైర్గజేంద్రైర్మణికనకజైः స్నాపితా హేమకుంభైः నిత్యం సా పద్మహస్తా మమావసుగృహే సర్వమాంగళ్యుక్తా స్వాహ. లక్ష్మీం క్షీరసముద్రాయతనయాం శ్రీరంగదామేశ్వరీం దాసీభూతసమస్తవేమృతాం లోకైకదీపాంకరాం స్వాహ. శ్రీమన్మందకటాక్షలబ్ధవిభూబ్రహ్మేంద్రగంగాధరాం త్వాం త్రైలోక్యకుటుంబినీం సరిజాం వందే ముకుందప్రియాం స్వాహ. సిద్ధలక్ష్మీర్మోక్షలక్ష్మీర్జయలక్ష్మీ సరస్వతి శ్రీర్లక్ష్మీర్వరలక్ష్మీశ్చ ప్రసన్నా మమ సర్వదా స్వాహ. వరాంకుశోపాశుభిమితముద్రాం కరేర్వహంतीं కమలాసనస్తాం బాలార్కకోటిప్రతిభాంతనేత్రాం భజేహమంబాం జగదీశ్వరీం తాం స్వాహ. సర్వమంగళమాంగళ్యే శివే సర్వార్థసాధికే శరణ్యే త్ర్యంబకే దేవి నారాయణి నమోస్తుతే స్వాహ. మహాదేవ్యై చ విద్మహే విష్ణుపత్న్యై చ ధీమహి తన్నో లక్ష్మీ ప్రచోదయాత్ స్వాహ. నారాయణాయ విద్మహే వాసుదేవాయ ధీమహి తన్నో విష్ణు ప్రచోదయాత్ స్వాహ. ఓం జాతవేదసే నమః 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 స్వాహ. ఓం సప్తవిప్పాయ నమః స్వాహ. ఓం సప్తవిప్పాయ నమః స్వాహ. ఓం సప్తవిప్పాయ నమః స్వాహ. ఓం సప్తవిప్పాయ నమః స్వాహ. ఓం సప్తజిహ్వాయ నమః స్వాహ. ఓం సప్తజిహ్వాయ నమః స్వాహ. ఓం సప్తజిహ్వాయ నమః స్వాహ. ఓం ఉత్తిష్ట పురుషాయ శిఖాయ వరి స్వాహ. ఓం హవ్యవాహనాయ నమః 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 స్వాహ. ఓం అశ్వోధరాయ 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 నమః స్వాహ. ॐ अश्वोदराय नमः स्वाहा। ॐ वैश्वानराय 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 नमः स्वाहा। ॐ कौमारतेजसे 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 नमः स्वाहा। ॐ विश्वमुखाय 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 नमः स्वाहा। ॐ देवमुखाय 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 नमः स्वाहा। ॐ सहस्रार्चिते हृदयाय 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 नमः स्वाहा। ॐ स्वस्तिपूर्णाय सरसे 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 नमः स्वाहा। ॐ उत्तिष्ठपुरुषाय शिखाय वट् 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 स्वाहा। ॐ धूमव्यापिने कवचाय हं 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 स्वाहा। ॐ सप्तपाय नेत्रताय भट् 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 स्वाहा। ॐ धनुर्धराय हस्त्राय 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 भट् स्वाहा। ॐ वैश्वानरजातवैदेहावहलोहिताक् सर्वकर्मान् साधय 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 स्वाहा। ॐ हिरण्याय नमः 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 स्वाहा। ॐ कनकायै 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 नमः स्वाहा। ॐ रक्तायै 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 नमः स्वाहा। ॐ कृष्णायै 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 नमः स्वाहा। ॐ सुप्रभायै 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 नमः स्वाहा। ॐ अतिरक्तायै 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 नमः स्वाहा। ॐ बहुरूपायै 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 नमः स्वाहा। ॐ वैश्वानरजातवेदेहावहलोहिताक् सर्वकर्मान् साधय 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 स्वाहा। ॐ उत्तिष्ठ पुरुषार्थमङ्गलोहिताक् सर्वकर्मान् साधय मे देहितापय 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 स्वाहा। ॐ चित्तिङ्गलहनहनदहदावच सर्वज्ञाज्ञापय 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 स्वाहा। ॐ हृदयाय नमः स्वाहा। हृदयाय नमः हृदयदेव्यै नमः स्वाहा। हसरसे स्वाहा शिरोदेव्यै नमः स्वाहा। ससिकाय हर्षिकादेव्यै नमः स्वाहा। ककवचाय हं कवचदेव्यै नमः स्वाहा। हनेत्रताय हर्षनेत्रदेव्यै नमः स्वाहा। सहस्राय विडहस्त्रदेव्यै नमः स्वाहा। अह कः अह ललितामहार्त्याय नमः स्वाहा। श्रीललितामहार्त्याय नमः। ॐ ऐं ह्रीं श्रीं ऐं सहलक्रीं नित्यक्लिन्ने मदद्रवे सौः आं कामेश्वरी नित्याय नमः स्वाहा। कामेश्वरी नित्याय नमः। आं ऐं भगभुगे भगिनी भगोदरे भगमाले भगवहे भगगुह्ये भगयोने भगनिपातिने सर्वभगवशङ्करे भगरूपे नित्यक्लिन्ने भगस्वरूपे सर्वाणि भगानि मे क्नयनाय वरदे रेते श्रेते भगक्लिन्ने क्लिन्नद्रवे क्लेदय द्रावय अमोघे विच्चे शुभे शोभय सर्वान् सत्त्वान् भगेश्वरी ऐं ब्लूं जं ब्लूं भें ब्लूं मों ब्लूं हें ब्लूं हें क्लिन्ने सर्वाणि भगानि मे वशमानय स्त्रीं हर ब्लीं ह्रीं आं भगमालिनित्यायै नमः स्वाहा। भगमालिनित्याय नमः। इं ॐ ह्रीं नित्यक्लिन्ने मदद्रवे स्वाहा। इं नित्यक्लिन्नात्याय नमः स्वाहा। नित्यक्लिन्नात्याय नमः। ईं ॐ क्रों ब्रों क्रौं ज्रूं च्रौं ज्रौं स्वाहा। ईं भेरुण्डानित्याय नमः स्वाहा। भेरुण्डानित्याय नमः। ॐ ॐ ह्रीं वह्निवासिन्यै नमः। ॐ वह्निवासिनीनित्याय नमः स्वाहा। ॐ ह्रीं क्लीं ऐं क्रों नित्यमदद्रवे ह्रीं ॐ महावज्रेश्वरी नित्याय नमः स्वाहा। ह्रूं ह्रीं शिवदूत्यै नमः। ह्रूं शिवदूते नित्याय नमः स्वाहा। शिवदूते नित्याय नमः। ॐ ऐं ह्रीं श्रीं ह्रूं ॐ हुं खे च क्षे च स्त्रीं ह्रूं क्षें ह्रीं पट् ह्रूं स्वरितानित्याय नमः स्वाहा। स्वरितानित्याय नमः। लुं ऐं क्लीं सौः लुं कुलसुन्दरे नित्याय नमः स्वाहा। कुलसुन्दरे नित्याय नमः। अलूं ह्रैं ह्रीं ह्रौं लूं नित्यानित्याय नमः स्वाहा। नित्यानित्याय नमः। ऐं ह्रीं फ्रें श्रूं क्रों आं क्लीं ऐं ब्लूं नित्यमदद्रवे ह्रूं फ्रें ह्रीं ऐं नीलपताकानित्याय नमः स्वाहा। नीलपताकानित्याय नमः। ऐं ब्यूं ऐं विजयानित्याय नमः स्वाहा। विजयानित्याय नमः। ॐ स्वां ॐ सर्वमङ्गलानित्याय नमः स्वाहा। सर्वमङ्गलानित्याय नमः। ॐ ॐ नमो भगवते ज्वालामालिनी देवदेवे सर्वभूतसंहारकारके जातवेदसि ज्वलन्ति ज्वल ज्वल प्रज्वल प्रज्वल ह्रां ह्रीं ह्रूं र र र र र हुं पट् स्वाहा। ॐ ज्वालामालिनित्याय नमः स्वाहा। ज्वालामालिनित्याय नमः। ॐ ऐं ह्रीं श्रीं अं कं चं आं चित्रानित्याय नमः स्वाहा। चित्रानित्याय नमः। अह पञ्चदशे ललितामहार्त्याय नमः स्वाहा। पञ्चदशे महाललितार्त्याय नमः। ऐं ग्लौं ह्रीं सहलक्षमालवीरं सौः सहलक्षमालवीरं सौः श्रीविद्यानन्दनाथात्मक चर्यानन्दनाथाय नमः स्वाहा। उड्डीशानन्दनाथाय नमः स्वाहा। प्रकाशानन्दनाथाय नमः स्वाहा। विमर्शानन्दनाथाय नमः स्वाहा। आनन्दानन्दनाथाय नमः स्वाहा। षष्ठेशानन्दनाथाय नमः स्वाहा। ज्ञानानन्दनाथाय नमः स्वाहा। सत्यानन्दनाथाय नमः स्वाहा। पूर्णानन्दनाथाय नमः स्वाहा। मित्रेशानन्दनाथाय नमः स्वाहा। स्वभावानन्दनाथाय नमः स्वाहा। प्रतिभानन्दनाथाय नमः स्वाहा। सुभगानन्दनाथाय नमः स्वाहा। ॐ ऐं ह्रीं श्रीं पराप्रकाशनाथाय नमः स्वाहा। परशिवानन्दनाथाय नमः स्वाहा। पराशक्त्याम्बाय नमः स्वाहा। कालेश्वरानन्दनाथाय नमः स्वाहा। शुक्लदेव्याम्बराय नमः स्वाहा। ॐ कुलेश्वरानन्दनाथाय नमः स्वाहा। ॐ कामेश्वराम्बाय नमः स्वाहा। ॐ भोगानन्दनाथाय नमः स्वाहा। ॐ क्लिन्नानन्दनाथाय नमः स्वाहा। ॐ समयानन्दनाथाय नमः स्वाहा। ॐ सहजानन्दनाथाय नमः स्वाहा। ॐ गगनानन्दनाथाय नमः स्वाहा। ॐ विश्वानन्दनाथाय नमः स्वाहा। ॐ विमलानन्दनाथाय नमः स्वाहा। ॐ मदनानन्दनाथाय नमः स्वाहा। ॐ भुवनानन्दनाथाय नमः स्वाहा। ॐ ललिताम्बायै नमः स्वाहा। ॐ स्वात्मानन्दनाथाय नमः स्वाहा। ॐ प्रियानन्दनाथाय नमः स्वाहा। ॐ अमुकानन्दनाथाय नमः स्वाहा। ॐ अमुकानन्दनाथाय नमः स्वाहा। ॐ अमुकानन्दनाथाय नमः स्वाहा। ॐ विष्णुर्विष्णुर्विष्णुर्विष्णुर्विष्णुः। ॐ ऐं ह्रीं श्रीं अं आं सौः त्रैलोक्यमोहनचक्राय नमः स्वाहा। अं अनिमासिद्ध्यै नमः स्वाहा। लं लघिमासिद्ध्यै नमः स्वाहा। मम महिमासिद्ध्यै नमः स्वाहा। ऐं एषित्वसिद्ध्यै नमः स्वाहा। वं वसित्वसिद्ध्यै नमः स्वाहा। वं प्राकामसिद्ध्यै नमः स्वाहा। भं मुक्तिसिद्ध्यै नमः स्वाहा। इं नित्यासिद्ध्यै नमः स्वाहा। वं प्राप्तिसिद्ध्यै नमः स्वाहा। सं सर्वकामसिद्ध्यै नमः स्वाहा। आं ब्राह्मी मात्रे नमः स्वाहा। ऐं माहेश्वरी मात्रे नमः स्वाहा। ॐ कौमारी मात्रे नमः स्वाहा। त्रें वैष्णवी मात्रे नमः स्वाहा। लूं वाराही मात्रे नमः स्वाहा। ऐं माहेन्द्री मात्रे नमः स्वाहा। औं चामुण्डा मात्रे नमः स्वाहा। अह महालक्ष्मी मात्रे नमः स्वाहा। द्रां सर्वसंख्योपनिमुद्राहिक्यै नमः स्वाहा। द्रीं सर्वविद्रावणिमुद्राहिक्यै नमः स्वाहा। क्लीं सर्वाग्रमुद्राहिक्यै नमः स्वाहा। ब्लूं सर्वशङ्करमुद्राहिक्यै नमः स्वाहा। सः सर्वोन्माद्रिमुद्राहिक्यै नमः स्वाहा। क्रों सर्वमहङ्कुशमुद्राहिक्यै नमः स्वाहा। ह्रीं सर्वखेचरमुद्राहिक्यै नमः स्वाहा। ह्रौं सर्वबीजमुद्राहिक्यै नमः स्वाहा। ऐं सर्वयोनमुद्राहिक्यै नमः स्वाहा। ह्रीं ह्रीं ह्रौं सर्वत्रगण्डमुद्राहिक्यै नमः स्वाहा। प्रकटयोगिनेभ्यः नमः स्वाहा। अं आं सौः त्रिपुराचक्रेश्वर्यै नमः स्वाहा। अं अनिमासिद्ध्यै नमः स्वाहा। द्रां सर्वसङ्ख्यामुद्राहिक्यै नमः स्वाहा। श्रीललितामहात्रिवन्दर्यै नमः स्वाहा। ॐ ऐं ह्रीं श्रीं ऐं क्लीं सौः सर्वासापरपरचक्राय नमः स्वाहा। आं कामाकर्षिण्यै नमः स्वाहा। आं बुद्ध्याकर्षिण्यै नमः स्वाहा। इं अहङ्काराकर्षिण्यै नमः स्वाहा। ऐं शब्दाकर्षिण्यै नमः स्वाहा। ॐ स्पर्शाकर्षिण्यै नमः स्वाहा। ॐ रूपाकर्षिण्यै नमः स्वाहा। ॐ रसाकर्षिण्यै नमः स्वाहा। ॐ गन्धाकर्षिण्यै नमः स्वाहा। लुं चित्ताकर्षिण्यै नमः स्वाहा। लूं धैर्याकर्षिण्यै नमः स्वाहा। ऐं श्रुत्याकर्षिण्यै नमः स्वाहा। ऐं नामाकर्षिण्यै नमः स्वाहा। ॐ बीजाकर्षिण्यै नमः स्वाहा। औं आत्माकर्षिण्यै नमः स्वाहा। अं अमृताकर्षिण्यै नमः स्वाहा। अह शरीराकर्षिण्यै नमः स्वाहा। गुप्तयोगिनेभ्यः नमः स्वाहा। ऐं क्लीं सौः त्रिपुरेश्वरीचक्रेश्वर्यै नमः स्वाहा। लं लघिमासिद्ध्यै नमः स्वाहा। द्रीं सर्वविद्रावणिमुद्राहिक्यै नमः स्वाहा। श्रीललितामहात्रिपुन्दर्यै नमः स्वाहा। विष्णुर्विष्णुर्विष्णुर्विष्णुर्विष्णुः। ॐ ऐं ह्रीं श्रीं ह्रीं ह्रीं क्लीं ह्रौं सर्वसौभाग्यदायकचक्राय नमः स्वाहा। कं सर्वसङ्ख्योपन्याय नमः स्वाहा। खं सर्वविद्रावण्याय नमः स्वाहा। गं सर्वाकर्षिण्याय नमः स्वाहा। घं सर्वाह्लादिन्याय नमः स्वाहा। ज्ञं सर्वसम्मोहिन्याय नमः स्वाहा। छं सर्वस्तम्भिन्याय नमः स्वाहा। छं सर्वजृम्भिन्याय नमः स्वाहा। जं सर्वसङ्कर्याय नमः स्वाहा। झं सर्वरञ्जनेभ्यः नमः स्वाहा। ज्ञं सर्वोन्मादन्याय नमः स्वाहा। ठं सर्वार्थसाधन्याय नमः स्वाहा। ठं सर्वसम्पत्तिपूर्ण्याय नमः स्वाहा। डं सर्वमन्त्रमये नमः स्वाहा। ढं सर्वद्वन्द्वक्षयङ्कर्याय नमः स्वाहा। सम्प्रदाययुगनेभ्यः नमः स्वाहा। ह्रैं ह्रीं ह्रूं त्रिपुराधिने चक्रेश्वर्यै नमः स्वाहा। ऐं येषुत्वहद्याय नमः स्वाहा। ब्लूं सर्वासङ्कर्यमुद्राहिक्यै नमः स्वाहा। श्रीललितामहात्रिपुन्दर्यै नमः स्वाहा। ॐ ऐं ह्रीं श्रीं ह्रैं ह्रीं ह्रौं सर्वार्धाचक्राय नमः स्वाहा। ऐं सर्वसिद्धिप्रदाय नमः स्वाहा। तं सर्वसम्पत्प्रदायिन्यै नमः स्वाहा। थं सर्वप्रियङ्कर्यै नमः स्वाहा। दं सर्वमङ्गलकारिण्यै नमः स्वाहा। दं सर्वकामप्रदाय नमः स्वाहा। नं सर्वदुःखविमोचन्यै नमः स्वाहा। पं सर्वमृत्युनिवारण्यै नमः स्वाहा। फं सर्वविघ्नवारण्यै नमः स्वाहा। भं सर्वाङ्गसुन्दर्यै नमः स्वाहा। भं सर्वसौभाग्यदायिन्यै नमः स्वाहा। क्रोतेरेगुणेभ्यः नमः स्वाहा। ह्रैं ह्रीं ह्रूं त्रिपुराश्रीचक्रेश्वर्यै नमः स्वाहा। वं वसित्वैत्यै नमः स्वाहा। सर्वोन्माद्रिमुद्राहिक्यै नमः स्वाहा। श्रीललितामहात्रिपुन्दर्यै नमः स्वाहा। ॐ ऐं ह्रीं श्रीं ह्रीं क्लीं ब्लीं सर्वरक्षाकरचक्राय नमः स्वाहा। मम सर्वज्ञानमये नमः स्वाहा। सर्वेश्वर्य। प्रदायिन्ये नमः स्वाहा लं सर्वज्ञानमये नमः स्वाहा वं सर्वव्याधिनिवारिण्ये नमः स्वाहा शं सर्वाधारस्वरूपाय नमः स्वाहा क्षं सर्वेप्सितप्रदाय नमः स्वाहा निगर्भयोगिनेभ्यः नमः स्वाहा ह्रीं क्लीं ब्लीं त्रिपुरमाने चक्रेश्वर्ये नमः स्वाहा वं प्राकामसिद्ध्ये नमः स्वाहा क्रों सर्वमहाङ्कुशमुद्राधिक्ये नमः स्वाहा श्रीललितामहात्रिपुरमन्दिरे नमः स्वाहा ॐ ऐं ह्रीं श्रीं सौः सर्वरोगहरचक्राय नमः स्वाहा अं अः ब्लूं वसलीवाग्देवताय नमः स्वाहा क्लीं कामेश्वरी वाग्देवताय नमः स्वाहा ऐं चं ब्रीं मोदिनी वाग्देवताय नमः स्वाहा तं यूं विमला वाग्देवताय नमः स्वाहा तं जिमीं अरुणा वाग्देवताय नमः स्वाहा पं ह्यूं जैनी वाग्देवताय नमः स्वाहा यं जिमीं सर्वेश्वरी वाग्देवताय नमः स्वाहा शं क्ष्मीं कौलिनी वाग्देवताय नमः स्वाहा रहस्ययोगिनेभ्यः नमः स्वाहा ह्रीं श्रीं सौः त्रिपुरार्थाचक्रेश्वर्ये नमः स्वाहा भुं भुक्तिहित्ये नमः स्वाहा सर्वकेचरमुद्राख्ये नमः स्वाहा श्रीललितामहात्रिपुरसुन्दर्यै नमः स्वाहा ॐ ऐं ह्रीं श्रीं यां रां रां वां सां द्रां द्रीं क्लीं ब्लूं सः सर्वजम्बनाभ्यां कामेश्वरी कामेश्वरबाणेभ्यः नमः स्वाहा यं धं सर्वसम्मोहनाभ्यां कामेश्वरी कामेश्वरधनुभ्यः नमः स्वाहा ह्रीं आं सर्वशङ्करणाभ्यां कामेश्वरी कामेश्वरपाशाभ्यः नमः स्वाहा क्रों क्रों सर्वस्तम्भनाभ्यां कामेश्वरी कामेश्वराङ्कुशाभ्यः नमः स्वाहा ह्रीं ह्रीं ह्रूं सर्वसिद्धिप्रदचक्राय नमः स्वाहा ऐं क्लीं ह्रं सौः श्रीमहात्रिपुरसुन्दर्यै नमः स्वाहा अत्र रहस्ययोगिनेभ्यः नमः स्वाहा ह्रीं ह्रीं ह्रूं त्रिपुराम्बाचक्रेश्वर्यै नमः स्वाहा इमित्याहित्यै नमः स्वाहा सर्वविधमुद्राहित्यै नमः स्वाहा श्रीललितामहात्रिपुरसुन्दर्यै नमः स्वाहा ॐ ऐं ह्रीं श्रीं पञ्चदशी सर्वान्नमयचक्राय मूलं श्रीललितामहात्रिपुरसुन्दर्यै नमः स्वाहा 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 ॐ ऐं ह्रीं श्रीं षडुष्योपनासां तुरीयविद्यायै तुरीयाम्बायै सर्वकामसिद्ध्यै ह्रीं ह्रीं ह्रूं सर्वत्रगण्डमुद्राहिक्ये महाशोरसे महात्रि श्री पराभट्टावृकायै श्रीललितामहात्रिपुरसुन्दर्यै नमः स्वाहा जगदम्बाय तन्नमः। ॐ तच्छंयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपते दैवी स्वस्तिरस्तनः स्वस्तिर्मानशेभ्यः ऊर्ध्वं जगातवेशं शन्नास्तुत्यपदे शञ्चतुष्पदे स्वाहा। ॐ सहस्रशीर्षा पुरुषः सहस्राख्यः सहस्रपात् स्वभावं विश्वदावृत्ता अत्यतिष्ठद्दिशां कुलज्ञ स्वाहा। पुरुषे वेदगुं सर्वं यद्भूतं यच्च भव्यं उतामृतत्वस्येशानः यदन्नेनातिरोहति स्वाहा। एतावानस्य महिमा अतोऽध्यायागश्च पुरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि स्वाहा। त्रिपादोऽद्वौ देत्पुरुषः पादोऽस्येह भवात्पुरः ततो विश्वन्यक्रामतु शासनानसने अभिस्वाहा। तस्मात् विराडजायत विराजोऽधिपुरुषः स दातोऽत्यरिच्यत पश्चाद्भूमथ परस्वाहा। यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तास्यासीदात्यं ग्रीष्मयत्नः शरद्रविस्वाहा। सप्तास्यासन्वरिदयः त्रिसप्तसमितकृताः देवा यज्ञं तन्वानाः अवत्नन् पुरुषं पुरुषं स्वाहा। तं यज्ञं बर्हिष प्रोक्षन् पुरुषं जातमकृतः तेन देवायदन्त सात्यार्षयश्चे स्वाहा। तस्मात् यज्ञात् सर्वृतः संवृतं बृहदात्यं पशोगस्तागश्चक्रे वायव्यानो आरण्यां ग्राम्याश्चे स्वाहा। तस्मात् यज्ञात् सर्वृतः अर्चः सामान्यज्ञे छन्दागुणयज्ञे तस्मात् तस्मादायत स्वाहा। तस्मादस्वायायन्त एके च भयाततः गावो यज्ञे तस्मात् तस्मात् जाता जावे स्वाहा। यत्पुरुषं यततः कतिदाव्यकल्पयन् मुखं किमस्य को बाहु कावूरुपादा उच्यते स्वाहा। ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरो तदस्यैत्वैश्यः पत्यागो शूद्राय जायत स्वाहा। चन्द्रमा मनसो जातः चक्षुः सूर्याय जायत मुखादिन्द्रश्चाग्निश्च प्राणात् वायुर्जायत स्वाहा। नाप्यासीदन्तरिक्षं शेष्णोत्योः समर्पिता पद्याम्बो मित्यष्टोत्तरातु तथा लोकागमकल्पयन् स्वाहा। वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णन्तमहस्तु पारे सर्वाणि रूपाणि विजित्य धीरः नामानि कृत्वा भवदन्यदास्ते स्वाहा। दाता पुरस्तात्यमदाजहार शक्रप्रविद्वान् प्रतिहस्तदष्टः तमेवं विद्वानमृतैः भवति नान्यः पन्थाय नायुज्यते स्वाहा। यज्ञेन यज्ञवेदन्त देवा तानि धर्माणि प्रथमान्यासन् तेहनागं महिमानः सन्ते यत्र पूर्वे सात्याः सन्ति देवाः स्वाहा। अद्भ्यः सम्बोधः पृथिव्यारसा आच्च विश्वकर्मणः समवर्तदादि तस्य त्वष्टा विदधद्रूपमेति तत्पुरस्य विश्वाजानमग्रे स्वाहा। वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णन्तमसः परस्तात् तमेवं वेत्ता इह भवति नान्यः पन्था विद्यते नाय स्वाहा। प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिं मरीचीनां पदमिच्छन्ति वेदः स्वाहा। यो देवेभ्यातपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमोर्जाय ब्राह्मणे स्वाहा। ऋतं ब्राह्मं जनयन्तः देवाग्रे तत्प्रवन्न यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवासन्वदे स्वाहा। ह्रीश्च ते लक्ष्मीश्च पत्न्यो अहोरात्रे पार्श्वे नक्षत्रानुरूपम् अश्विनो व्यात्तं स्वाहा। इष्टं मनिषाना अमं मनिषाना सर्वं मनिषान स्वाहा। तच्छंयो रामृणीमहे गातुं यज्ञाय गातुं यज्ञपते दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जगातुभेषजं षण्णास्तुतिपदे षञ्चतुष्पदे स्वाहा। ॐ शान्ति शान्ति शान्तिः। ॐ यस्ते मन्योविदत्तत्रसायकसहोजः विश्वमानसगो साज्ञामदा समार्यन्तया युजासास्कृतेन सहसा स्वाहा। मन्युरिन्द्र मन्युरेवासुदेव मन्युर्होतावरुणो जातवेदाः मन्युं विषयते मानुषीर्याः पाहिनो मन्यो तपसा सा स्वाहा। अभिः मन्यो तपस्तवीयान् तपसा युजा विजहि शत्रून् अमित्रः वृत्रः तस्या च विश्वावसोऽन्याभरात्तन्न स्वाहा। त्वं हि मन्याभिभोत्योजा स्वयंभूर्वामो अभिमातिशाः विश्वचर्षणिः सहरिः सह आवानस्नान् स्वजप्रतनासुरे स्वाहा। अभागस्सन्नोपरे एतोऽस्मि तव कृत्वा तविहश्च प्रचयतः तन्ता मन्याकृत्येलाहं स्वातनोर्बलदेया आयमेहि स्वाहा। अयन्ते अस्नुमेह्यर्वाक्प्रतीचेन सोहरे विश्वदायः मन्यो आवज्रन्नभिमामावृत्सहना वदस्यो नृतभो व्यापे स्वाहा। अविप्रेहि दक्षिणतो भवामेधा वृत्राणि जङ्घना बभूरिं जुहोमि ते तरुणं मध्वो अग्र उभा उपांश प्रथमापि भाव स्वाहा। त्वया मन्यो सरसमार्जन्तो हर्षमानास दृशितामृत्तः सिग्नेशवायुदासंसिषा आनाभिप्रेन्तनुरो अग्निरोप स्वाहा। अग्निरेव मन्यात्तिः सहस्रतेनानेर्न स्तोरे होतये एति हत्वा शत्रून्निभयस्व वेदो जामिमानो विमुखो स्वाहा। सहस्वमन्याभिमातिमस्मै रोजन् ऋणन् प्रमृणन् प्रेहि शत्रूनो उग्रन्ते बाजो नन्वारुर्देव सेवसन् स्वाहा। एको बहो नाम शमन्यवेरुतो विषं विषं युधे संसिषादि अकृतरुक्तया आयुजावैञ्जमन्त्रं घोषं विजयाय कर्महे स्वाहा। विजयशकृन्दैवानवब्रवोऽस्माकं मन्यादिभयवः प्रेन्ते नाम सौरेकमेव सत्तादवत्संयदा भवत स्वाहा। आभूत्या सहजावत्सायकसो अविपरिशभवतवत्तरं तत्ता आनोमन्यासामेत्ये एतमहावनस्य वरोतसंसुजे स्वाहा। सन्दृष्टन्दनोभयं समाकृतमस्मभ्यं दत्तां वननस्य मन्योः वेन्ददा आना हृदये शत्रवपरा आजिदास आपनलयन्तां स्वाहा। धन्वनागा धन्वनाजिजेम धन्वना तीव्रा समतो अजेम धनशत्रो अरपकामं कृणोतु धन्वना सर्वा प्रतिशो अजेम स्वाहा। शान्ता पृथिवेशो मन्तरिक्षञ्जोर्नो देव्यभयन्नोऽस्तु शिवादिश प्रतिशो दिशो नापो विश्वतः परिपान्तु सर्वतः శాంతి శాంతి స్వాహా. అమ్మవారికి ఇచ్చిన కూడా వేసారు బాగా చేస్తున్నాను. అష్టదిక్పాలకి ఓమింద్రం వాస్తుస్రావామేద్రేభ్యాస్మాకమస్తు కేవల స్వాహా. ఇంద్రం దిక్పాలకాయ నమ అగ్నిం దూతం రణేమే హోతారం విశ్వేశం. हस्ते यज्ञस्य कृतं स्वाहा अग्निं दिक्पालकाय नमः यमाय सोमगं श्रीतमाय जुहुता हविः यमगोह यज्ञागत्य स्वाहा यमं दिक्पालकाय नमः ॐ मोशनपरा प्राणिर्दर्शना आवदेत् पतेष्टदश्न्यासः स्वाहा निर्दं दिक्पालकाय नमः इमं मे वर्णश्रेयः मत्याचमणया सामवश्चराजके स्वाहा वर्णं दिक्पालकाय नमः तव वायुवृतस्तरेत्तश्च अवाव्यावृणीमहे स्वाहा वायुं दिक्पालकाय नमः सोमाधेनुको सोमार्वन्तमासगो सोमो वीरं ददातु साधन्यं विदत्सगो सभयं विदश्नमन्योसादस्मै स्वाहा कुबेरं दिक्पालकाय नमः समेषा आनन्दजगदस्वस्तिदेन्यन्मम वसे होमहे वयं पोषानो यथा वेदसा मसत्कृते रक्षसा भारतदस्वस्तये स्वाहा ईशानाय लोकपालकाय नमः ऊर्ध्वोषणोते तिष्ठाते मनसवता ऊर्ध्ववाजस्यमिताय रङ्गिर्वाकर्भिरुप्यामहे स्वाहा ऊर्ध्वपुरुषाय नमः द्रव्यामुपस्थेर्या होमद्रव्यान्द्रोदाय अभिगार्या ॐ स्याना पृथिवी भवानक्षरा निवेशने यच्चानः सर्वः प्रथा स्वाहा पृथिव्याय नमः द्रव्यामुपस्थेर्या ఒకసారి अग्नये सृष्टकृते स्वाहा अग्नये सृष्टकृते नमः అక్షతం నీళ్ళు తీసుకుని అస్య క్రమణః హోమ ప్రతిష్ఠా సంపూర్ణతాబలహిత్యర్థం సర్వేణ జయాది హోమం కరిష్యే చేస్తున్నాను బాబు గారు. అవే చెప్తాను ఇంకా స్వాహాకారాలు ఉన్నాయి. ఓం చిత్తం చ స్వాహ చిత్తాయ నమః చిత్తశ్చ స్వాహ చిత్తాయ నమః ఆగోతం చ స్వాహ ఆగోత్యాయ నమః ఆగోతిశ్చ స్వాహ ఆగోత్యాయ నమః విజ్ఞాతం చ స్వాహ విజ్ఞాతం నమః విజ్ఞానం చ స్వాహ విజ్ఞానం నమః మనశ్చ స్వాహ మనసేద నమః శక్రే చ స్వాహ శక్రేభ్య నమః దర్హ చ స్వాహ దర్శాయ నమః పూర్ణమాస చ స్వాహ పూర్ణమాసాయ నమః బృహత్ చ స్వాహ బృహతాయ నమః రథంతరం చ స్వాహ రథంతరాయ నమః ప్రజాపత్యానందాయ విష్ణే ప్రాయ చతుర్క ప్రతనాత్యేష తస్మై సర్వమంత్రసర్వాప్యేష స్వాహ ప్రజాపతయే నమః. అక్షతలు తీసుకోండి. అయిపోయింది ఆల్మోస్ట్. అనేన ప్రాతఃకాలస్మి అంబాహవనాంగస్యేన మహాపూర్ణాహుతి మహోష్యామి ఇది సంకల్ప్య. ఓం దారుఘ్రేతేనాత్యేన శుచం పూరయత్వా ఏకం एकं द्वे त्रीणि पञ्च षट् ॐ सप्तते अग्ने समेध सप्त यप्पा सप्तरशयः सप्तदाम प्रियाणि सप्तहात्ता सप्तदात्ता नयन्ते सप्तयानेरावृणस्व घृतेन स्वाहा. చెప్పండి అందరూ కూడా కూర్చోండి. ఎక్కడ వాళ్ళు అక్కడ కూర్చోండి. అగ్నయే సప్తవత ఓం పూర్ణాహుతిముత్తమాంజహోతి సర్వం why పూర్ణాహుతిః అస్యామేవ ప్రతిష్టతి వసోద్ధారాంజహోతి వసోర్మేధారా తదేవా ఏషా హోయతే కృతస్య వాయేన మేషాధార ముష్మిన్ లోకే భిన్నమానోపతిష్టదాత్యేన జోహతి తేజోవాద్యం తేజోవసోత్తార తేజసేవాస్మే తేజోవరిం తేజో కామా why వసోత్తార కామానేవావరిందే. ఒకసారి కూర్చున్నారు. ప్రదక్షిణపదే పదే పాపోహం పాపకర్మాహం పాపాత్మా పాపసంభవः త్రాహి మాన్ కృపయా దేవ శరణాగతవత్సరణాశ్చరణాస్తి त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष हुताशनः। ॐ यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि प्रणश्यन्ति प्रदक्षिणपदे पापोऽहं पापकर्माहं पापात्मा पापसम्भवः त्राहि मान् कृपया देव शरणागतवत्सल अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष हुताशनः।